श्री शनि स्तोत्रम। यह पुरा राज्य भ्रष्टाई नलाई पलदो किले स्वप्ने सौरिहि स्वयं मंत्रम सर्व काम फलप्रदम क्रोडम नीलांजनम प्रख्यम नीलजिमुत्सन्निभ्रम छाया मातंड संभूतम नमस्यामि शनैश्चरम्। ओम नमो कपुत्राय शनैश्चराय निहारवर्णा जन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकशापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंककाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाई नलाई पलदो किले स्वप्ने सौरिहि स्वयं मंत्रम सर्व काम फलप्रदम क्रोडम नीलांजनम प्रख्यम नीलजिमुत्सन्निभ्रम छाया मातंड संभूतम नमस्यामि शनैश्चरम्। ओम नमो कपुत्राय शनैश्चराय निहारवर्णा जन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकशापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंककाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाई नलाई पलदो किले स्वप्ने सौरिहि स्वयं मंत्रम सर्व काम फलप्रदम क्रोडम नीलांजनम प्रख्यम नीलजिमुत्सन्निभ्रम छाया मातंड संभूतम नमस्यामि शनैश्चरम्। ओम नमो कपुत्राय शनैश्चराय निहारवर्णा जन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकशापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा
न भवति कदाचन। ध्वजनी धामनी चैव कंककाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि सनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदोकिले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंककाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि सनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदोकिले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंककाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि सनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदोकिले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन।
क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा नामानि शनि भार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदोकिले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा नामानि शनि भार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदोकिले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा नामानि शनि भार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदोकिले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः
स्तोति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदो किले। स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं। छाया मातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तोति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदो किले। स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं। छाया मातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तोति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदो किले। स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं। छाया मातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय।
स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलायि फलदो किले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलायि फलदो किले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते। गार्गे कौशिकस्यापि पिप्लादो महामुनिः। शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्ककाली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलायि फलदो किले स्वप्ने सौरिः स्वयं मन्त्रं
सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते गार्गे कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंककाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टायि नलाई फलदोकिले स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनं प्रख्यं नीलजिमुत्सन्निभ्रं छायामातण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमो कपुत्राय शनैश्चराय निहारवर्णाजन्नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फले प्रदो मे भव सूर्यपुत्रे। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्ने स्वपि न जायते गार्गे कौशिकस्यापि पिप्लादो महामुनिः शनैश्चरे कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो प्रभुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्लादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंककाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्यामा नित्यं जपति यः पुमान् तस्य दुःखः विनश्यन्ति सुखे सौभाग्यं वर्धते। श्री शनि स्तोत्रम् सम्पूर्णम्।